पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः
शतकेशाय च नमः सहस्राय च शतधन्वने च नमो शीर्षाय च शिबिविष्टाय च नमो वीरुष्टमाय चेषुमते च नमो रसाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अभियाय च प्रथमाय च नमः आशवे चाचिराय च शीघ्रियाय च शीघ्र्याय च नमः पूज्याय च संज्ञाय च नमः स्तोत्रस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अनजाय च नमो मध्यमाय च अगङ्गाय च नमो च कन्याय च पुत्र्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वज्ञाय च कन्याय च नमः श्लोक्याय च वसाम्याय च नमो वन्याय च नक्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्रेणाय च आशुरताय च शूराय च अभिन्दते च नमो वर्गिने च वरुदिने च नमो बिल्विने च कवचिने च श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृष्टवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमः तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः स्मृत्याय च पत्याय च नमः आट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैशन्याय च नमः पूज्याय च वट्याय च नमो वट्याय च वट्याय च नमो मेघ्याय च विद्युत्याय च नमः दीप्त्याय च सत्याय च नमो वाक्याय च देश्याय च वास्तव्याय च वास्तुवाय च ॐ हर हर नमः सोमाय च रुद्राय च नमः साम्नाय च अरुणाय च नमः चन्द्राय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हस्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः दीर्घ्याय च पूज्याय च नमः आर्याय च वाव्याय च नमः करणाय च उत्करणाय च नमः आधार्याय च लाभ्याय च नमः शक्याय च प्रेम्याय च नमः सिकल्याय च प्रभाव्याय च नमः हिरण्याय च प्रपद्याय च नमः किरुशिलाय च क्षयनाय च नमः कपर्दिने च पुरस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्तल्याय च केत्याय च नमः काट्याय च कत्परेष्ठाय च नमो हृदयाय च जिवेत्याय च नमः पांसव्याय च रजस्याय च नमः सूर्याय च सनस्याय च सूर्याय चोलभ्याय च नमः पूर्ण्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पुरमाणाय च विघ्नते च आख्खिदते च प्रख्खिदते च नमो वत्किरिकेभ्यो देवानां हृदयेभ्यो विक्षीणकेभ्यो नमो विचिन्वत्तेभ्यो नमः आशीर्हतेभ्यो नमः आमीभक्तेभ्यः द्रावे अन्धधस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मावेर्मारोहो येषां किञ्चनामवत् या ते रुद्रशिवा तमोऽस्तु शिवा विश्वाहवेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमां रुद्राय तपसेन वर्धिने क्षयद्वीराय यथा नश्चवसद्विपदे चतुष्पदे विश्वं पुष्टग्रामे अस्मिन्ननादुरम् मृडानो रुद्रो तनोमयस्पृधि क्षयद्वीराय विनेमते यक्षञ्चयोऽस्य मनुरायजे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो वर्धकं मानवुक्षं तमुतमानवुक्षितम् मानोपदीं पितरं मोदमातरं प्रियामानस्तवो रुद्ररीरिषः मानस्तोके